श्रीवल्लभगणपति श्रीसिद्धिदेवी श्रीबुद्धिदेवी श्लोकगलु श्रीवल्लभगणपतिश्लोक बीजापूरगदेक्षु कार्मुकभुजा चक्राब्जपाशोत्पल व्रीह्यग्रस्वविषाणरत्नकलशा प्रोद्यत्कराम्भोरुहा ध्येये वल्लभया च पद्मकराया श्लिष्टोज्ज्वलद्भूषया विश्वोष्पत्तिविनाशसंस्थितिकरो विघ्नो विशिष्टार्थ पीतवर्णाम् द्विनेत्राम् तामेकवक्त्राम्बुजद्वयाम् नवरत्नकिरीटाम् च पीताम्बरसुधारिणीम् वामहस्ते महापद्मं दक्षे लम्बकरान्विताम् जाजीचम्पकमालाञ्च त्रिभङ्गीं ललिताङ्गिकां गणेशदक्षिणे भागे गुरुः सिद्धिं तु भावयेत् श्रीबुद्धिदेवी श्लोका द्विहस्ताञ्च द्विनेत्रां तामेकवक्त्रां त्रिभङ्गिकां मुक्तामणिकिरीटाञ्च दक्षे हस्ते महोत्पलं वामे प्रलम्बहस्ताञ्च दिव्यां हरसुधारिणीम् श्याम वर्ण निभां बास्वत सर्वा भरण भूषितां पारिजातोत पाश्वके ध्यात्वा बुद्धिं सुरूपां समर्चये देशिकोत्तमहां